नमो नमः पत्राचारद्वारा इति पाठ्यक्रमस्य प्रवेशः इति पुस्तकस्य अनुशिक्षणे भवताम् स्वागतम् अद्य वयम् तृतीयपाठस्य द्वितीयं भागं पठामः अस्मिन् भागे वयम् इति विषयम् पठामः संस्कृते संख्यावाचकाः अनेके शब्दाः सन्ति प्रथमं वयम् एकतः नवपर्यन्तं सङ्ख्याः पठामः अहं वदामि भवन्तः अनुवदन्तु एकम् द्वे त्रीणि चत्वारि पञ्च

इतोपि दश इति संख्यायाः योजनेन का संख्या प्राप्यते दश इति संख्यायां इतोपि दश इति संख्या योज्यते तर्हि विंशतिः इति संख्या भवति अर्थात् दश दश विंशतिः इति भवति पुनः पश्यन्तु विंशतिः इति संख्यायां

संख्या प्राप्यते चत्वारिंशत् इति सङ्ख्यायां दश इतोपि योजनेन का संख्या प्राप्यते चत्वारिंशत् इति दश योजनेन पञ्चाशत् इति संख्या प्राप्यते एवमेव एव अग्रे षष्ठिः सप्ततिः अशीतिः नवतिः शतम् इति सङ्ख्याः भवन्ति एकवारं पुनः वदामः दश विंशतिः त्रिंशत् चत्वारिंशत् पञ्चाशत् षष्टिः सप्ततिः अशीतिः नवतिः शतम् इति

ಇತಿ ಸಂಖ್ಯಾ ಭವತಿ ದಶ ಇತಿ ಸಂಖ್ಯಾಯಾಂ ನವ ಇತಿ ಸಂಖ್ಯಾ ಯೋಜನೇನ ನವದಶ ಇತಿ ಸಂಖ್ಯಾ ಭವತಿ ನವದಶ ಇತಿ ಸಂಖ್ಯಾಯಾಃ ಉಚ್ಚಾರಣಂ ಏಕೋನ ವಿಂಶತಿಃ ಇತ್ಯಪಿ ಕರ್ತುಂ ಶಕ್ಯತೆ ಅಗ್ರಿಮಾ ಸಂಖ್ಯಾ ಅಸ್ತಿ ವಿಂಶತಿಃ ಇತಿ ವಿಂಶತಿಃ ಇತಿ ಸಂಖ್ಯಾಯಾಂ ಏಕ ಇತಿ ಸಂಖ್ಯಾ ಯೋಜನೇನ एकविंशतिहि इति संख्या भवति विंशतिहि इति संख्यायाम् द्वे इति संख्या योजनेन द्वादविंशतिहि इति संख्या भवति विंशतिहि इति संख्यायाम् त्रेणि इति संख्या योजनेन त्रयोविंशतिहि इति संख्या भवति विंशतिहि इति संख्यायाम्

नवविंशतिः इति सङ्ख्यायाः उच्चारणम् एकोनत्रिंशत् इत्यपि कर्तुं शक्यते अग्रिमा सङ्ख्या अस्ति त्रिंशत् इति अत्र एकद्वित्र्यादिसङ्ख्यायोजनेन क्रमशः सङ्ख्या भवति एकत्रिंशत् द्वात्रिंशत् त्रयस्त्रिंशत् चतुस्त्रिंशत् पञ्चत्रिंशत् षट्त्रिंशत् सप्तत्रिंशत् अष्टत्रिंशत् नवत्रिंशत् अथवा एकोनचत्वारिंशत् इति उच्चारणं भवति अग्रिमा सङ्ख्या अस्ति चत्वारिंशत् इति अस्यां सङ्ख्यायामपि एकं द्वे संख्यानां योजनेन क्रमशः एकचत्वारिंशत् द्विचत्वारिंशत् त्रिचत्वारिंशत् चतुश्चत्वारिंशत् पञ्चचत्वारिंशत् षट्चत्वारिंशत् अष्ट सप्तचत्वारिंशत् अष्टचत्वारिंशत् नवचत्वारिंशत् अथवा एकोनपञ्चाशत् इति उच्चारणं कर्तुं शक्यते अग्रिमा सङ्ख्या अस्ति पञ्चाशत् इति इतः अग्रे अपि क्रमशः सङ्ख्यां पठामः एकपञ्चाशत् द्विपञ्चाशत् त्रिपञ्चाशत् चतुःपञ्चाशत् पञ्चपञ्चाशत् पंचा षट्पञ्चाशत् सप्तपञ्चाशत् अष्टपञ्चाशत् नवपञ्चाशत् अथवा एकोनषष्टिः इति उच्चारणं कर्तुं शक्यते अग्रिमा सङ्ख्या अस्ति षष्टिः षष्टितः अग्रे अपि सङ्ख्यां क्रमशः पठामः एकषष्टिः द्विषष्टिः त्रिषष्टिः चतुष्षष्टिः पञ्चषष्टिः षड्षष्टिः सप्तषष्टिः अष्टषष्टिः नवषष्टिः अथवा एकोनसप्ततिः इत्यपि उच्चारणं कर्तुं शक्यते तदनन्तरम्

उच्चारणं कर्तुं शक्यते तदनन्तरम् अशीतिः एकाशीतिः द्व्यशीतिः त्र्यशीतिः चतुरशीतिः पञ्चाशीतिः षडशीतिः सप्ताशीतिः अष्टाशीतिः नवाशीतिः ಅಥವಾ ಏಕೋನ ನವತಿಹಿ ಇತಿ ಉಚ್ಚಾರಣಂ ಕರ್ತುಂ ಶಕ್ಯತೆ ತದನಂತರಂ ನವತಿಹಿ ಏಕನವತಿಹಿ ದ್ವಿನವತಿಹಿ ತ್ರಿನವತಿಹಿ ಚತುರ್ನವತಿಹಿ ಪಂಚನವತಿಹಿ ಷಣ್ಣವತಿಹಿ ಸಪ್ತನವತಿಹಿ ಅಷ್ಟನವತಿಹಿ अथवा इति उच्चारणं शक्यते शतम् सर्वदा सङ्ख्यायाः गणना दक्षिणतः वामं प्रति भवति संस्कृते पूर्वं लघुसङ्ख्यायाः पठनं भवति यथा एकाधिकं शतम् द्व्यधिकं शतम् अनेन प्रकारेण संख्या अग्रे अपि भवति गणितशास्त्रे संख्यावाचकाः शब्दाः परार्धपर्यन्तं भवन्ति संख्यानां दशगुणोत्तरसंज्ञाः एताः भवन्ति पश्यन्तु एकं दश शतं सहस्रम् अयुतं लक्षं प्रयुतं कोटिः अर्बुदम् अब्जं खर्वः निखर्वः महापद्म शङ्खः जलधिः अन्त्यम् महाशङ्खः परार्धम् लिङ्गानुसारम् సంఖ్యానాం సంఖ్యానాభేదే ఏక ద్రయర స్త్రీలింగే ఏకా ద్వే నపుంసకలింగేకం దేత్రీ చరి అధునాహరణ పశ్యం

यथा पुल्लिङ्गे चत्वारः बालकाः स्त्रीलिङ्गे चतस्रः बालिकाः नपुंसकलिङ्गे चत्वारि पुस्तकानि इति एवंविधरूपाणि भवन्ति पञ्चतः नवदशपर्यन्तं सङ्ख्यायां लिङ्गभेदः न भवति केवलं पुल्लिङ्गे एव भवति यथा पञ्चबालकाः सन्ति विंशतेः आरभ्य नवनतिं यावत् सङ्ख्या नित्यस्त्रीलिङ्गे भवति अपि च एकवचने एव प्रयोगः भवति उदाहरणम् यथा विंशतिः सैनिकाः सन्ति त्रिंशत् अजाः चरन्ति एतावत्पर्यन्तं संस्कृतसङ्ख्या इति विषयः पठितः एतावता तृतीयपाठस्य द्वितीयभागः समाप्तः अग्रिमभागे पुनः मिलामः धन्यवादः